सर्वेभ्यः श्रोतृवृन्दवृन्दारकेभ्यो नमो नमः। संस्कृतभाषोपनिबद्धं पुस्तकत्रयं मत्पुरतो वर्तते। त्रीणि पुस्तकानि सन्ति। तेषु पुस्तकद्वयं सद्यः प्रकाशितं, तृतीयं च पुस्तकं पुरा क्वचित् प्रकाशितम् अभवत्। मया तु सद्यः समुपलब्धम् इति कृत्वा तद्विषये अपि विचारः अत्रैव मया विधीयेत इति चिन्तितम्। प्रथमं पुस्तकं वर्तते प्रतिपत्प्रकाशः। प्रतिपत्प्रकाशोऽयं शशिकिरणानां वर्तते। अत्र प्रतिपत् शुक्लपक्षस्यैव प्रतिपद् वर्तते इति मन्ये, न तु कृष्णपक्षस्य। शुक्लपक्षस्य प्रतिपदि शशिकिरणाः विद्योतन्ते। प्रतिपत्प्रकाशः इति पुस्तकस्य प्रणेता वर्तते वी.एन्. शशिकिरणः। प्रसाराङ्गम् इत्यनेन कर्नाटकसंस्कृतविश्वविद्यालयसंस्थेन पुस्तकमिदं प्रकाश्यतां नीतम्। एषमः 25-द्विसहस्रतमे वर्षे एव प्रथमं संस्करणम् एतस्य प्रकाश्यतां गतं। 100 रूप्यकाणि केवलं मूल्यम्। अत्र विश्वविद्यालयस्य कुलपतिवर्याणाम् आदौ वचनं वर्तते कर्नाटकसंस्कृतविश्वविद्यालयस्य कुलपतिमहोदयानां, यतोहि कर्नाटकसंस्कृतविश्वविद्यालयस्य प्रकाशनमिदं वर्तते। अहल्यादेवी एस् अहल्या सा कुलपतिर्वर्तते। तया सम्यक् पृष्ठद्वयात्मकं प्रतिवचनम् अत्र प्रादायि। अत्र भगवत्पादमाहात्म्यम् इति अस्य लेखस्य प्रशंसा विशिष्य अहल्यावर्यया कृता। अहल्या इति शुद्धं मुद्रापितम् इत्यपि शोभनं, यतोहि प्रायशः उत्तरभारतेषु अहिल्या इति वर्तनी प्रयुज्यते। अस्मिन् लेखे अहल्यावर्या वदति यत् कृष्णम् अद्वैततत्त्वं दर्पणवत् पाठकानां सम्मुखं प्रस्तुतीकरोति शशिकिरणः इति छन्दोगतिरिति प्रबन्धः छन्दशास्त्रस्य कश्चन अतिमहान् प्रबन्धो वर्तते। तद्विषयेपि अत्र लेखः संयोजितः वर्तते। शशिकिरणवर्याणाम् अत्र या सोपज्ञा सामग्री संकलिता सा बोधः इति द्वयोः खण्डयोः समावेशिता वर्तते। बोध इति खण्डे भगवत्पादमाहात्म्यं, छन्दोगतिः, रघुवंशसमीक्षा इति लेखत्रयम् अनुसंधान समन्वितं, गवेषणापूर्णं, क्वचित् चिन्तनकणिकाः आविष्कुर्वत् लेखत्रयमत्र संकलितं वर्तते। मोदः इति खण्डे 12 शीर्षकेषु शशिकिरणस्य सोपज्ञानि काव्यानि संकलितानि सन्ति। पंचवक्त्रपञ्चकं, पुराणशिशुस्तुतिः, भूतपञ्चकशंसनं, वारिधिवैभवं, महीद्रमहिमा, निर्झरचारुता, शचीपतिशरासनं, भगणगुणकणिकाः, श्लाघ्यः प्रकाशोदयः, विदुलक्ष्मीविंशतिः, समस्यापूर्तयः, प्रकीर्णपद्यानि इति 12 शीर्षकानि सन्ति। तेषु क्वचित् देवतास्तुतिः, क्वचित् निसर्गरामणीयकं, क्वचित् विविधानि मुक्तकपद्यानि इति वैविध्यं वर्तते। शशिकिरणोऽयं शतावधानी रागणेशवर्याणां भास्करप्रतिभा या प्रतिभा वर्तते तया विद्योतितः अभिनवः कश्चन शशि संस्कृतसाहित्याकाशे उदीयाय
अत्र भगवत्पादमाहात्म्यम् इति अत्यन्तमेव विशद विवेचन पुरस्सरं शंकर भगवत्पादानां यच्चिन्तनं वर्तते तेषां च यद् अवदानं तदधिकृत्य विवेचनं प्रस्तौति। अत्र जाग्रत स्वप्न सुषुप्ति संज्ञा तिस्रो अवस्था आदौ विचारिता। तत्र कथं पुरुषः एकाकी नैव रमते आनन्त्यस्य अनुभवं वाञ्छति इति तस्य कृते सर्वेपि संरम्भाः प्रवर्तन्ते। भगवत्पाददृशा साधनमार्गाः अस्मिन् लेखे विचारिताः। ज्ञानकर्म भक्तित्रयम् इत्यनयोः ज्ञानकर्म भक्तित्रयाणां स्वरूपं शंकरमतेन विचारितम्, अध्यासस्वरूपमपि प्रामाणिकतया विचारितम्, अध्यारोपप्रक्रियायाः विशदं विवेचनं कृतं। शंकरभगवत्पादस्य ग्रन्थराशिविषये विचारः कृतः। छन्दोगतिरिति अत्यन्तमेव महत्वपूर्णः निबन्धः अस्मिन् संकलने समायोजितः वर्तते। आधुनिककाले छन्दशास्त्रस्य कश्चन अभूतपूर्वः विकासः प्रत्यग्रप्रातिभोन्मेषसमन्वितः समजायत। आ पिङ्गलात् आ भरतमुनेः आ नाट्यशास्त्राद्वा आ छन्दोमञ्जर्या आवृत्तरत्नाकरात् छन्दशास्त्रविचारपरम्पराया वर्तते। सा परंपरा आधुनिके काले संस्कृतसाहित्ये अभिनवोन्मेषं प्राप्तवती, यतो हि तत्र नवीनछन्दसां परिकल्पना बहुशः विधीयन्ते स्म छन्दशास्त्रनिपुणैः सुकविभिः। तथैव छन्दशास्त्रविषये सूक्ष्मेक्षिकया विचारः प्रावर्तत। एतादृशः विचारः पूर्वं केवलम् 11 शतके क्षेमेन्द्रेण सुव्रततिलकनाम्नि स्वकीये ग्रन्थे विहितः। तत्र तेन नवीनः मार्गः छन्दोविचारविषये प्रकटितः। तस्य मार्गस्य पुनरुद्घातः आधुनिके काले सञ्जातः। कस्य कवेः कीदृशं छन्दः, कस्य कवेः प्रतिभा कस्मिन् छन्दसि रमते इति विशिष्य विचारः। छन्दसां रसभावेन सह सम्बन्धः, रसभावयोः छन्दसां च सम्बन्धः इत्यपि पुष्कलः विचारः आधुनिके काले विहितः वर्तते। यतो हि छन्दशास्त्रपरम्परा संस्कृतसाहित्यपरम्परासु संस्कृतसाहित्य विकासे यथा स्फुटी भवति तथा अन्यासां भाषाणां साहित्ये तथा न भवति। किन्तु कन्नडभाषायाः छन्दोगतिरिति प्रबन्धे ग्रन्थकर्त्रा यादृशः विचारः कृतः सः पूर्वः वर्तते। यत्र हलायुधव्याख्या संवलितानि छन्दसूत्राणि सुधा संवलितं नामलिंगानुशासनम, जयकीर्ति विरचितं छन्दोनुशासनम, अभिनव भारती संवलितं नाट्यशास्त्रम, शार्ङ्गदेव विरचितः संगीत रत्नाकरः इति एतादृशाः एतादृशान् ग्रन्थान् आधारीकृत्य कश्चन सुधियाम् उत्सवः विरचितः ग्रन्थकर्त्रा इति शशिकिरणः अभिप्रैति। सर्वथा अनुपमं सुदुर्लभं व्याख्यानं छन्दोगतिकर्त्रा स्वकीये ग्रन्थे विहितः। यतो हि यादृशः विचारः अनेन ग्रन्थकर्त्रा छन्दोगतिकारेण छन्दसः लयस्य च अन्तःसम्बन्धमधिकृत्य विहितः, तत्र कश्चन विशेषो वर्तते। तत्र लयानुसारेण कथं यतिर्भवति तेन कथम् अर्थो विद्योतते इति लय विषये चिन्तनम्। कृष्णभट्टः यः छन्दोगति इति ग्रन्थस्य प्रणेता वर्तते तेन विहितः। संगीतशास्त्रेण छन्दशास्त्रेण च
आधारः तेन गृहीतः गानावसरेऽपि निःशब्दक्रियाभिर्वा कथं कालो मीयते। छन्दशास्त्रे कालमानं कथं भवति इति लयस्य नाना प्रकाराः कृष्णभट्टेन छन्दोगतिरिति प्रबन्धकारेण विहिता। एतादृशस्य ग्रन्थस्य इदं प्रथमतया संस्कृतसमाजेन परिचयः समुपलब्धः। अत्र छन्दसां विवेचने यत् नावीन्यं वर्तते तत् नावीन्यं नितरामेव अभिनन्द्यं वर्तते। रघुवंश समीक्षा वर्तते तृतीयः लेखः। रघुवंश समीक्षा इति शीर्षकः। अत्र कालिदासीयस्य रघुवंशस्य समीक्षा विहिता वर्तते। अत्र नावीन्यं तथा किमपि नास्ति। रघुवंशमधिकृत्य नाना टीकाः सन्ति। तत्र टीकाकारैः बहवः विचाराः सूक्ष्मेक्षिकया विहिताः सन्ति। आधुनिकैरपि विद्वद्भिः रघुवंशमधिकृत्य बहुशः विवेचनं कृतं। कालिदास की समीक्षा परंपरा इति मम ग्रन्थः वर्तते। तत्रापि तैस्तैः टीकाकारैः रघुवंशस्य आलोडनं विलोडनं च कृत्वा कथं तत्र रत्नानि गवेषितानि इति मया विचारः कृतः वर्तते। किन्तु अनेन शशिकिरणेन केचन नवीनाः सन्दर्भाः नवीनाश्च विशेषाः रघुवंशात् समुद्घाटिताः सन्ति। तत्र बहुव्रीहिसमासग्रथनम् इति प्रकरणम् अस्मिन् लेखे वर्तते। तत्र बहुव्रीहिसमासानां नाना उदाहरणानि रघुवंशात् प्रायशः पृष्ठत्रये तेषां पद्यानां पताकाभिः सङ्केतः विहितः। येषु बहुव्रीहिसमासस्य विशिष्टः प्रयोगः वर्तते। नैके प्रसङ्गाः रघुवंशात् अनेन समुद्घाटिताः सन्ति। यथा सुप्रभातवर्णनं वीररसस्य परिपोषः यथा रघुवंशे विहितः। रघुवंशस्य अङ्गीरसस्तु वीररसः एव स्यात्। कालिदासः वीररसस्यापि महाकविर्वर्तते इति रघुवंशात् स्फुटीभवति। यथा तेन रघोः वर्णनं कृतम्। इन्द्रेण युध्यति रघुः ग्रहाणशस्त्रं यदि सर्ग एष ते न खल्व निर्जित्य रघुं कृती भवान् इति रघु इन्द्रं समाह्वयति। एतादृशः ओजस्वी प्रवाहः वीररसस्य सर्वत्र रघुवंशे दरीदृश्यते। रामस्य परशुरामेण सह यः संघट्टः वर्तते अत्यन्तमेव ओजस्वी भाषया कालिदासेन निरूपितं। रघुवंशे विशिष्टाः प्रसङ्गाः सन्ति। तेषां सविस्तरः विचारः विहितः। अन्ते च अग्निवर्णप्रकरणं यद् वर्तते तद्विषये बहुशः मया पूर्वमपि उक्तं वर्तते। तस्य परंपरा अनेन समुद्घाटिता। इत्थं च शतपृष्ठात्मकस्यास्य पुस्तकस्य प्रथमः बोधः यः खण्डः वर्तते स तु खण्डः प्रायशः 70 पृष्ठेषु विस्तारितो वर्तते। मोदः यः वर्तते अपरः द्वितीयः खण्डः स 30 पृष्ठात्मकः प्रायशः वर्तते। तत्र अयं यः वर्तते शशिकिरणः शतावधानिना संस्कृतकाव्योद्याने रोपितः कश्चन पादपः अयं वर्तते। सम्प्रति अयं पल्लवितः पुष्पितः आमोदं किरति इति यस्य काव्य रचनाः पाठम् अनुभूयते। भाषायाः काचन प्रौढिर्वर्तते। क्वचित् अप्रयुक्तशब्दानां प्रयोगाः सन्ति। ये दक्षिणभारते संस्कृतसाहित्यकाराः सन्ति तेषां प्रबन्धेषु काव्येषु वा क्वचित् एतादृशाः प्रयोगाः दरीदृश्यन्ते ये अस्माकम् उत्तरभारतीयानां कृते क्वचित् अपरिचिताः भान्ति। यथा मया उदितम् अत्र कानिचित् काव्यानि देवतास्तुतिविषयकाणि सन्ति।
देवता रहस्यं विज्ञाय देवता स्तुतिर्विधीयते इति अत्र विशेषः। पंचवक्त्र पंचकम् इति भगवन्तं शिवं स्तौति। आह्वानहीनः किल सप्ततन्तुं भस्मावशेषं विकृतं विधाय ध्रुवं धिनोषि श्रितहव्यवाहस्त्रिनेत्र किं त्वयि उपपन्नमेतत्। अत्र भक्तिप्रवणः कविः आराध्यमपि व्यङ्ग्यविषयी करोति इति। सप्ततन्तुं भस्मावशेषं विकृतं विधाय श्रितहव्यवाह आह्वानहीनः ध्रुवं धिनोषि इति किं त्वयि उपपन्नम् इति प्रश्नः वर्तते। क्वचित् क्वचित् आशयः न स्फुटी भवति। अत्र उपजाति छंदः पंचवक्त्र पंचके राराजते तथैव पुराण शिशु स्तुति इत्यत्र वसन्ततिलका छन्दस्य मनोहारिता वर्तते। अत्र दशावतार स्मरणं विहितं। मत्स्यासनैव कमठोऽपि किरीर्नसिंहः। अत्र किटिरिति मुद्रितं। किटिरिति शब्दः भवति वा न वा इति अहं नैव जानामि। किरीरिति स्यात्। मत्स्यासनैव कमठोऽपि किरीर्नसिंहः स्याद्वामनोऽपि न परश्वद रामनामा। रामो न गोकुलयुवा न जिनो न कल्किः सर्वो दरो भवतु शिशु प्रणयावतारः इति तत्र पुराण शिशु माहात्म्यम् अत्र गीतं। वारिधिवैभवम् इति रमणीयं काव्यं वर्तते। अत्र क्वचित् कवेर्मनोदशा अपि प्रकटीभवन्ति। प्रथमे एव पद्ये समुद्रतीरे मनुजादिवानिशं लिखन्ति नामानि चिरत्वलिप्सया परन्तु फेनस्मितभूषितोऽम्बुदिस्तरङ्गहस्तैरवमार्ष्टिनिर्दयम् इति मार्मिकी उक्तिर्वर्तते। मनुष्यस्य अमरत्वकांक्षा महत्वाकांक्षा या वर्तते तया प्रेरितः मनुष्याः ये तत्र पर्यटकाः समायान्ति समुद्रतीरे विलासं विधातुं ते तत्र सिकतासु स्वकीयनाम विलिखन्ति। समुद्रः फेनसमूहैः हसति तरङ्गहस्तैश्च तानि नामानि मार्जयति इति अत्र या क्षणभङ्गुरता वर्तते जीवनस्य मनुष्यस्य या लिप्सा वर्तते तामधिकृत्य व्यङ्ग्यप्रहारः विहितः। महिद्रमहिमा महिद्र इति माउण्टेन् इति आङ्ग्लभाषायां पर्वतः तदधिकृत्य रमणीया कविता वर्तते। अत्रैव अग्निपर्वतः इति उपशीर्षकं वर्तते। तत्र ज्वालामुखिपर्वतानां साधु वर्णनं विहितम्। एवमेव निर्झरचारुता शचीपतिशरासनम् इंद्रधनुषा वर्णनं कृतम्। अत्र चतुर्षु पद्येषु भगणगुणकणिकाः भगणशब्दस्य प्रयोगं कुरुते तारासमूह इत्यर्थे। कल्पनाः रमणीयाः क्वचित् क्वचित् सन्ति। अत्र उत्प्रेक्षा विहिता उपरागचिकीर्षुणा हठादवकृष्टस्य विदुन्तु देनयः निपपातविदो स तारका वपुषा स्वेदकणो विराजते। तारका वपुषा स्वेदकणाः सन्ति इति
राहुणा यदा हठात् चन्द्रः आकृष्टः तदा तस्य स्वेदकणा ये निपतिताः ताः भगणगुणकणिकाः भवन्ति इति एतादृशी उत्प्रेक्षा अनेन विहिता। क्वचित् क्वचित् पुरातनाः ये कवयः सन्ति तेषां कल्पना विलासमसौ अनुहरति इति आधुनिकतापि क्वचित् वर्तते। परंपराया रक्षापि विहिता समस्यापूर्तयः इति अत्र बह्व्यः समस्याः साधु पूरिताः सन्ति। 20 प्रायः समस्याः अत्र श्लोकेषु संपूर्तिद्वारेण प्रस्तुताः। क्वचित् क्वचित् अप्रयुक्त शब्दानां प्रयोगो दृश्यते। यथा प्रथमायामेव समस्यायां या पूर्तिर्विहिता विहेठक इति पदस्य प्रयोगः विहिता, तथापि सर्वथा स्वागतार्हः प्रतिपत् प्रकाशः वर्तते। अयं च शशिकिरणस्य अभिनवः उदयः वर्तते, तं स्वागतीकुर्मः। अयं प्रतिपत् प्रकाशः लघुपुस्तकम्। एतस्य प्रकाशनविषये मूल्यविषये च मया सूचितं। द्वितीयं पुस्तकं यद्वर्तते श्रौतयज्ञप्रभा। श्रौतयज्ञप्रभा इति पुस्तकं वर्तते। एतदपि लघुपुस्तकं वर्तते। 570 पृष्ठात्मकमेव केवलं वर्तते। डी दयानाथ अस्य पुस्तकस्य प्रणेता वर्तते। केन्द्रीय संस्कृत विश्वविद्यालयश्च वर्तते प्रकाशकः। केन्द्रीय संस्कृत विश्वविद्यालये अभिनवोन्मेषः संस्कृतस्य क्वचित् सम्प्रति अनुभूयते, जायमानोऽनुभूयते। एषमः प्रकाशितः प्रबन्धोऽयं 60 रूप्यकाणि मूल्यं वर्तते। अयं यः डी दयानाथः वर्तते, असौ तमिलनाडुप्रदेशस्य कडलूरुमण्डल संस्थिते अहीन्द्रपुरग्रामे जनिं लेभे। अयं सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयस्य वैदिकपौरोहित्यकर्मकाण्डविद्याशाखायां सहायकाचार्यत्वेन कार्यरतो वर्तते। महामहोपाध्यायानां एनवर्दाचार्याणां सान्निध्ये कृष्णयजुर्वेदस्य अभ्यासः अनेन विहितः। तैत्तिरीयशाखायाः तिरुपतिस्थे राष्ट्रीय संस्कृत विश्वविद्यालये अध्ययनमनेन व्यधायि। अनन्तरं च श्रीवेङ्कटेश्वर वेद विश्वविद्यालयात् यजुर्वेदभाष्ये आचार्योपाधिः अनेन सम्प्राप्तः। केन्द्रीय संस्कृत विश्वविद्यालयादेव विद्यावारिधिरिति उपाधिमयं लेभे। तिरुपतौ सत्यवागीश्वर घनपाठि गुरुचरणानां मार्गदर्शने वेदभाष्य श्रोत्र सूत्र ग्रंथानां अध्ययनमसौ अकार्षीत्। अयम् आचार्यवर्याणां रामानुजदेवनाथवर्याणां तनयः वर्तते। रामानुजदेवनाथवर्याः प्रातः स्मरणीयाः सन्ति। नितरां समुज्ज्वलं तेषां चरितं, हृद्यं निर्वद्यं अनवद्यं तेषां सर्वमपि आचरणम् अभवत्। अनेन जनेन प्रत्यक्षं सान्निध्यं तेषां बहूनि वर्षाणि प्राप्तः इति सौभाग्यमेव। अयं स्वकीयं मनुते ते इदानीं दिवङ्गताः। अयं डी दयानाथः क्वचित् बाल्यकाले मया दृष्टः स्यात्। इदानीं रामानुजदेवनाथनवर्याणाम् अयं पादपः प्रक्षायितः वर्तते इति दर्शं
आनंदो अनुभूयते श्रौतयज्ञे विशेषज्ञता वर्तते अस्य दयानाथस्य यतो हि वेदः अस्य विषयः वर्तते। अत्र यज्ञशब्दार्थः विचारितः आदौ श्रौतकर्मस्वरूपं विचारितं श्रौतकर्मणां प्रकाराः तथैव यज्ञानाम् एकविंशतिप्रकाराः ते विवेचिताः द्विविधाः श्रौतयागाः निरूपिताः। अनन्तरं च अग्न्याधानप्रक्रिया विचारिता आधानक्रमः संभाराः द्रव्याणि पात्राणि च विचारितानि। श्रौतयज्ञेषु वानस्पत्यसंभाराः के उपादीयन्ते इत्यपि विचारः कृतः। अनन्तरं च अग्निहोत्रदर्शपूर्णमास आग्रयण चातुर्मास्य निरूढपशुबन्ध सौत्रामणि पिण्डयज्ञ इत्यादि श्रौत यज्ञानां प्रामाणिकं विवेचनं विहितं। प्रातः सवनं माध्यन्दिन सवनम् इति सायं सवनम् इति क्वचित् भवेत्। एतेषामपि त्रयाणामपि सवनानां विचारः अत्र कृतः। तथैव च उक्थ्यविचारः कृतः। वाजपेयस्य अग्निचयनस्य राजसूयस्य अश्वमेधस्यापि अत्र स्वरूपं विचारितं वर्तते। ये वेदस्य छात्राः सन्ति विश्वविद्यालयेषु वेदमधीयानाः सन्ति तेषां कृते नितरां लघुग्रन्थोऽयम् उपादेयः वर्तते। अत्र परिशिष्टभागे यज्ञपात्राणां परिचयः प्रदत्तः। अत्यन्तमेव दुर्लभं विवेचनं विहितं यतो हि शफौ कौ वर्तते इति अहं नैव जानामि स्म। अत्र शफः उदुम्बरवृक्षनिर्मितः भवति इति स्पष्टीकृतं। तथैव महावीरः उपयमनी इति उदुम्बरवृक्षनिर्मितैव काचन दर्वी भवति उपयमनी इति नाना उपकरणानि श्रौतयज्ञेषु यानि उपादीयन्ते तेषां प्रामाणिकं विवेचनं कृतम्। एतादृशानां प्रायशः 30 प्रायाणाम् उपकरणानां विवेचनम् अत्र परिशिष्टभागे विहितः। कात्यायन आपस्तंभ श्रौतसूत्रादि ग्रन्थान् आधारीकृत्य श्रौतयज्ञानां विवेचनं दयानाथेन विहितं। दया विहिता अनेन अस्मादृशाः ये श्रौतयाज्ञविषये सर्वथा अज्ञानतिमिरान्धग्रस्ताः सन्ति तेषां कृते इति अयं धन्यवादार्हो वर्तते। तृतीयं पुस्तकं यद् मदीये करतले लसति तत्पुस्तकं महापण्डितस्य राजेन्द्रप्रसादशर्मणो वर्तते। द्वौ राजेन्द्रप्रसादशर्मणौ मया विज्ञायते। एकस्तु असमप्रदेशे निवसति। अयं च राजेन्द्रप्रसादशर्मा राजस्थानीयः वर्तते। प्रायशः समग्रमेव जीवनम् अनेन राजस्थानविश्वविद्यालये अध्यापनं कुर्वता एतावता यापितं। सेवानिवृत्त्यनन्तरमपि असौ सरस्वतीं सम्यक् सेवमानो वर्तते। प्रतिवर्षं नानाग्रन्थाः अस्य प्रकाश्यम् आयान्ति। अत्यन्तमेव अध्यवसायी वर्तते। अयं ग्रन्थस्तु क्वचित् पुरा प्रकाशितः मया इदानीं समुपलब्धः। तस्यैव कृपया अयं दर्शनविभागस्य राजस्थानविश्वविद्यालयस्थस्य जयपुरनगरगतस्य प्रकाशनं वर्तते। 93 ऊनविंशशततमे पुस्तकमिदं प्रकाशितं। पुस्तकस्य नाम वर्तते बौद्धार्थबाह्यार्थपर्यालोचनम्। अत्र शब्दार्थमीमांसा विषयः वर्तते। बौद्धार्थबाह्यार्थयोः कः समन्वयः, कश्च सम्बन्धः, बाह्यार्थो भवति वा न वा, केवलं बौद्ध एव अर्थो वा भवति अथवा केवलं बाह्यार्थो वा स्यात् इति नाना मतानि यानि सन्ति। पाणिनेः महाभाष्यात् भर्तृहरेः प्रकाश कौस्तुभात् न्यायमीमांसाः नागेशभट्टात् तेषां नानामतानां विचारः
अस्मिन् ग्रन्थे विहितः वर्तते। अत्यन्तमेव गहनोऽयं विषयः वर्तते। अत्र बौद्धपदार्थानङ्गीकारे यः दोषः भवति तस्य विवेचनं साधु विहितं। नागेशभट्टस्य अध्ययनं पंचमे प्रकरणे विस्तरेण ग्रंथकर्त्रा अत्र प्रस्तुतम्। न्यायमीमांसा शास्त्रयोः बौद्धार्थबाधकयुक्तीनां या समीक्षा भवति सापि अत्र अनेन प्रतिपादिता वर्तते। व्याकरणशास्त्रस्य विशिष्टाध्ययनम् अत्र विहितं। तत्र व्याकरणशास्त्रपरम्परायाम् पाणिनेः ये आचार्याः सन्ति तेषां सर्वेषामेव मतानि शब्दार्थबोधविषये अत्र संकलितानि सन्ति। महाभाष्यमधिकृत्य द्वितीयः अध्यायः, प्रतिहरिमधिकृत्य तृतीयश्च अध्यायः अत्र वर्तते। समग्रं विवेचनं भारतीयपरम्परायां, भारतीयविचारपरम्परायां शब्दार्थ विषये यः वर्तते, यद्वर्तते तस्य अत्र उन्मीलनं ग्रन्थकारेण व्यधायि इति उपादेयः ग्रन्थः वर्तते। अत्र केवलं क्षणच्छविरेव प्रदर्शयितुं शक्यते। विस्तरेण विवेचनं तु न एतावता कर्तुं शक्येत इति त्रयाणामपि ग्रन्थानां ये ग्रन्थकाराः सन्ति तेभ्यः साधुवादान् वितीर्य अत्रैव विरमामि। सर्वेभ्यः श्रोतृजनेभ्यः पुनरपि धन्यवादाः। नमो नमः।